दुर्गे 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 दुर्गे। सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनं। विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगदिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। दुर्गे दुर्गे। चतुर्थोऽध्यायः। जखन महिषासुरके वध केलखिन हैं भगवती दुर्गा, तऽ सब देव पितर सब मिलके महारानीके स्तुति कऽ रहल छथिन जे ई चारिम अध्याय जे शक्रादय अछि इएह स्तुति कऽ रहल छथिन। बस ओ हम कनि गुनगुना रहल छी, त्रुटिके लेल क्षमा चाहब। शक्रादया सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टवो प्रणतिनं रसिरोधरांसा वाग्भिः देव्या जया ततमिदं जगदात्मशक्त्या निःशेखदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विदधातु शुभानिशानः। यस्याः प्रभावमतुलं भगवाननन्तो ब्रह्मा हरश्च नहि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या श्रीः स्वयं सुकृतिनां भवनेक्ष्वलक्ष्मीः पापात्मनां कृतधियां हृदये खुबुद्धिः श्रद्धा शतां कुलजना प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेखुचरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेखु हेतु समस्तजगता त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूता मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समास्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु देवी। स्वाहा शिवै पितृगणस्य च स्वाहा शिवै पितृगणस्य च मुक्तिहेतु रुच्यार्जसे त्वमत एव जनेष्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसेषु नियतेन्द्रियतत्त्वसारै मोक्षार्थिभिर्मुनिभिरस्तसमस्तदुःखैर् विद्यासि सा भगवती परमाहि देवी शब्दात्मिका सुविमलार्घ्यजुखाङ्निधाना मुद्गेथराम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनूरसङ्गा श्रीकैटभारिहृदये ककृताधिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा एखात्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्याद्भुतं प्रहृतमातरुखा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटे कराल मुद्यच्छसाङ्कसदृशच्छवियन्न सद्य प्राणान् मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन। देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदास्तमेत नेतं बलं सुविपुलं महिषासुरस्य ते सम्पदा जनपदे खुधनानि तेखां जसांसि न च सीदति धर्मवर्ग धान्यास्त एव निभृतात्मजभृत्यदारा येषां सदा हृदयदा भवति प्रसन्ना धर्म्याणि देवी सकलानि सदैव कर्मा नित्यादृता प्रतिदिनं सुकृते करोति स्वर्गं प्रयाति च ततो भवति प्रसादा। लोकत्रयेऽपि फलदाननुदेवितेन। दुर्गे स्मृता हरसि भीतिमशेखजन्तो स्वस्थैः मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम्। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नोन्महितान् विनिहंसि देवि। दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरेषु यात् प्रहिणोषि शस्त्रम्। लोकान् प्रयान्तु रिपवोऽपि शस्त्रपूता एत्थं मतेर्भवति ते क्वपि तेऽपि साध्वी। एत्थं मतेर्भवति ते क्वपि तेति साध्वी। खड्गप्रभानि करविस्फुरणैस्तथोऽग्रे शूलाग्रकान्तिनिवहेन दृशो सुराणां। यन्नागता विलयमंसिमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत्। दुर्वृत्तवृत्तशमनं तव देवीशीलं रूपं तथैतद्विचिन्त्यमतुल्यमन्ये। वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरीक्ष्वपि प्रकटितैव दया त्वयेत्थं। केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र। चित्ते कृपाशमरनिष्ठुरतां च दृष्ट्वा त्वयेव देवि वरदे भुवनात्रयेऽपि। त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा। नीता दिवं रिपुगणा भयमाप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते। सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षमारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। यथा योग्यं तथा कुरु, यथा योग्यं तथा कुरु।